श्रीरामनगर में सहस्राब्दि उत्सवाल सीएम केसीआर हाजर श्री श्री त्रिदंडी चिन्नजीआर स्वामी कल आये आशीस केसीआर सहस्राब्दि उत्सव निर्वहण आयनक चिन्नजीआर दग्गर चूपिंचार सहस्राब्दि उत्सवाल सदर्भंग श्रीरामनगर में भक्ति भाव उप्पोंगुतोंदि भूलोक वैकुंठाने चूसी भक्तजन तरिस्तुन्नारु 12 रोजुल पाटु जरगनुन्न ई महाक्रतुवुलो रेंडो रोजु उत्सवालु कनुल पंडुगा सागायि यागशालालो अग्निहोत्रम आविष्करण 1035 कुंडलाल्लो श्री लक्ष्मीनारायण होमं जरिगिंदि ई होमान्नि 5000 मंदि ऋत्विकुलु निर्वहिंचारु सहस्राब्दि समारोह वेडुकलकु ई नेल 6న ఆంధ్రప్రదేశ్ ముఖ్యమంత్రి వైఎస్ జగన్ మోహన్ రెడ్డి విచ్చేరునట్లుగా నిర్వాహకులు ఓ ప్రకటనలో తెలిపారు. ఇక సమతామూర్తి స్ఫూర్తి కేంద్రాన్ని జగన్ సందర్శిస్తారని లక్ష్మీనారాయణ మహాయాగ క్రతువులో పాల్గొంటారని పేర్కొన్నారు. ఇక రేపు ప్రధాని మోడీ హైదరాబాద్ రానున్నారు. అటు రామానుజ విగ్రహ ఆవిష్కరణలో మోడీ పాల్గొననున్నారు. సమతామూర్తి విగ్రహాన్ని జాతికి అంకితం చేయనున్నారు ప్రధాని. खाण अविद्या या मायेचा पुरातन शक्ति नाम सहस्रेणा नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्व पाप विशुद्धात्मा याति ब्रह्म सनातनम् वासुदेव भक्तानां अशुभं विद्यते क्वचित् जन्म मृत्यु चरा व्याधि भयं नैवोपजायते मदीयान श्रद्धा भक्ति समन्वितः इच्छेतात्म सुख क्षांति श्री सहस्राब्दि उत्सवाल्लो भागंगा मूडो रोजु शुक्रवारं उदयं 8 गंटल नुंची रात्रि 8 गंटल वरकु यागशालालो होम पूजा कार्यक्रमालु कोनसागनुन्नायि. ऐश्वर्य प्राप्तिकै श्री लक्ष्मी नारायण अष्टि सत्संतानानिकै वैनादेयष्टि सहा श्री लक्ष्मी नारायण अष्टोत्तर सतनाम पूज प्रवचनालु उंटायि. जगत्वसेवत्ततीतं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च आगमान् बलरूपगुणान्वितः भयान्मुच्येत भीतस्तु मुच्येतापन्नापदः स्तुवन्नाम सहस्रेणा नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्व पाप विशुद्धात्मा याति ब्रह्म सनातनम् वासुदेव भक्तानां अशुभं विद्यते क्वचित् जन्म मृत्यु चरा व्याधि भयं नैवोपजायते मदीयान श्रद्धा भक्ति समन्वितः इच्छेतात्म सुख क्षांति श्री धृति स्मृति कीर्ति क्रोधो न चमात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमे चंद्रार्क नक्षत्रं शोभोर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः सुरगन्धर्वं सयक्षोरगराक्षसं जगद्वसेवत्ततीतं कृष्णस्य सचराचरम् सत्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमान् बलरूपगुणान्वितः भयान्मुच्येत भीतस्तु मुच्येतापन्नापदः स्तुवन्नाम सहस्रेणा नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्व पाप विशुद्धात्मा याति ब्रह्म सनातनम् वासुदेव भक्तानां अशुभं विद्यते क्वचित्
जन्म मृत्यु जरा व्याधि भयं नैवोपजायते जेतात्म सुख क्षांति श्री धृति स्मृति कीर्ति भवन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमे चन्द्रार्क नक्षत्रं कन्दिशो भूर्महोदधि वासुदेवस्य वीर्येण विधृतानि महात्मनः गन्धर्वं सयक्षोरगराक्षसं जगद्वसेवत्ततीतं कृष्णस्य सचराचरम् वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमान् बलरूपगुणान्वितः भयान्मुच्येत भीतस्तु मुच्येतापन्नापदः स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव।